ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು 3ನೇ ಫಾಲ್ಗುಣ ಶನಿವಾರ ಮತ್ತು ಇಂದು ನಾವು ಶ್ರೀ ಆಂಜನೇಯ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಸಾಕ್ಷಾತ್ ಮಹೇಶ್ವರ ದೇವ್ರೇ ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಮತ್ತು ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಅಥವಾ ಜಪಿಸಿದ್ರೆ ಚಿಂತಿಸಿದ ಕಾರ್ಯಗಳಲ್ಲೆಲ್ಲ ಶೀಘ್ರದಲ್ಲಿ ಮತ್ತು ಸಂಶಯವಿಲ್ಲದೆ ಸಫಲತೆ ದೊರೆಯುತ್ತದೆ. ಹೀಗೆಂದು ಮಂತ್ರದಲ್ಲೇ ಹೇಳಲಾಗಿದೆ. ನಕಾರಾತ್ಮಕ ಶಕ್ತಿಗಳು ಹತ್ತಿರವೂ ಬರುವುದಿಲ್ಲ. ಶನಿದೋಷದಿಂದ ಹಾನಿ ಉಂಟಾಗುವುದಿಲ್ಲ. ರೋಗ ನಾಶವಾಗ್ತದೆ. ಶತ್ರು ಬಾಧೆ ದೂರವಾಗ್ತದೆ. ಧ್ಯಾನ ಮಾಡಲು ಈ ಮಂತ್ರ ಸಹಾಯ ಮಾಡ್ತದೆ. ಕೀರ್ತಿ ದೊರೆಯುತ್ತದೆ. ಹನುಮಂತ ದೇವರ ಜೊತೆ ಶ್ರೀರಾಮದೇವರ, ಶ್ರೀ ಲಕ್ಷ್ಮಣ ದೇವರ ಹಾಗೂ ಸೀತೆ ಮಾತೆಯ ಕೃಪೆಯೂ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಮನಸ್ಸಿನ ಚಿಂತೆಗಳೆಲ್ಲ ದೂರವಾಗ್ತವೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಇವರಲ್ಲಿ ಯಾರು ಗಣಪತಿ ದೇವರ ತಾಯಿ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ನಾರಾಯಣಸ್ವಾಮಿ ಎಂಸಿ. ನಾರಾಯಣಸ್ವಾಮಿಯವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರ್ಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಆಂಜನೇಯ ದೇವರು ಯಾರ ಪುತ್ರರು? ಎ ವಾಯುದೇವರ ಪುತ್ರರು, ಬಿ ಕೇಸರಿರಾಜರ ಪುತ್ರರು, ಸಿ ಅಂಜನಿ ಮಾತೆಯ ಪುತ್ರರು, ಡಿ ಇವರೆಲ್ಲರ ಪುತ್ರರು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಮಹೇಶ್ವರ ಪ್ರೋಕ್ತ ಆಂಜನೇಯ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಆಂಜನೇಯ, ಜೈ ಶ್ರೀರಾಮ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं, पूजितं सर्वदेवैश्च राक्षसान्तकं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं, पूजितं सर्वदेवैश्च राक्षसान्तकं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं, पूजितं सर्वदेवैश्च राक्षसान्तकं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं, पूजितं सर्वदेवैश्च राक्षसान्तकं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं, पूजितं सर्वदेवैश्च राक्षसान्तकं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं, पूजितं सर्वदेवैश्च राक्षसान्तकं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं, पूजितं सर्वदेवैश्च राक्षसान्तकं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं, पूजितं सर्वदेवैश्च राक्षसान्तकं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं, पूजितं सर्वदेवैश्च नमामि ब्रह्मचारिणं, पूजितं सर्वदेवैश्च शीघ्रमेव न संशयः। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं पूजितं सर्वदेवैश्च राक्षसान्तं नमाम्यहम्। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः।